श्रीलक्ष्मीद्वादशनामस्तोत्रम्। श्रीदेवी प्रथमं नाम, द्वितीयममृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं लोकसुन्दरी, पञ्चमं विष्णुपत्नी च, षष्ठं स्याद्वैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शार्गिणी प्रोक्ता, दशमं देवदेविका, एकादशं तु लक्ष्मी स्यात्, द्वादशं श्रीहरिप्रिया। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम्। इति श्रीलक्ष्मीद्वादशनामस्तोत्रम्।